सगन्धिं पुष्टिवर्धनो गुरुवारिकमिव वन्दना नृत्योपक्षीयमामृताहाद भस्मपरिकल्पयामि ओम अनादिशाश्वतं शान्तं चैतन्यं च स्वरूपको चिद्वत्सरुषभाकारं चदङ्गं लिङ्गधारणो भस्मपरिकल्पयामि गन्धद्वारान्तरादर्शादिमुद्रान् करिष्ये ईश्वरेकं सर्वभूतानां स्वामिहो भक्पयेऽस्मिनो दिव्यपरिमलगन्धान् धारयामि कुङ्कुमं काञ्चनो दिव्यो कामिन्याः कामसम्भवः कुङ्कुमेनार्चिते दिव्यमनस्कान्तिमयस्समे कुङ्कुमविलेपनं समर्पयामि ओम ओम मातृभ्यो नमः ओम पितृभ्यो नमः ओम आचार्येभ्यो नमः ओम इष्टलिंग देवताभ्यो नमः ओम स्थानलिंग देवताभ्यो नमः ओम वाणीरण्यगर्भाभ्यां नमः लक्ष्मी नारायणाभ्यां नमो नमः श्रीमद्वामहेश्वराभ्यां नमो नमः अयं मुहूर्तः शुभमुहूर्तोऽस्तु नेत्राजम्य प्राणानायम्य नमः शम्भवे तमयो भवेत नमः शङ्कराय तमयस्कराय नमः शिवाय च शिवतराय च ओम पृथिव्याः मेघो पृथ्वी कूर्मो देवता सुदलस्कन्धः आसने विनियोगः अनन्तासनाय नमः प्रणवस्य परब्रह्मर्षे परमात्मा देवता दैवे गायत्री छन्दः प्राणायामे विनियोगः ओम भूः ओम भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्य ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि यो यो न प्रचोदयात् ओम शिवशो शम्भोराज्ञया प्रवर्तमानस्य आद्य ब्राह्मणः द्वितीयपरार्थे श्री श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे कृष्णाकावेर्योर्वतदेशे अस्मिन् दिव्यालये समस्तदेवता वर्तमानेश्वर गुरुचरणसन्निधौ शालिवाहनचके अस्मिन् वर्तमानेन व्यावहारिक चान्दमानेन प्रभवादेशस्य संवत्सराणां मध्ये श्री क्रोधिनाम संवत्सरे दक्षिणायने अथ मार्गशिरमासे वासरस्तु वासरः भृगुवासरे प्रातःकाले शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणशे संस्थायाम् अस्यां शुभदिनां श्रीमान् श्रीमतः गोत्रोद्भवस्यात् तिरुपतिनामयस्यात् सह कुटुम्बानाम् అందరూ గోత్రాలు అనుకోండి నానా గోత్రోద్భవస్యాత్ అందరూ పేరు అనుకోండి నానా నామధేయస్యాత్ సపుత్రే పుత్రకస్యాత్ సభాంధవస్యాత్ సపరివారస్యాత్ అందరూ మమ అస్మాకం సహ కుటుంబానాం క్షేమ స్థేమ స్థైర్య ధైర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్య అభి వృద్ధ్యత్వం ధర్మ అర్థ కామ మోక్ష చతుర్విధ ఫల